ेत्तिपुरुषम् प्रकृतिं च गुणे सह सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते यः एवं वेत्ति पुरुषम् प्रकृतिं च गुणैः सः सर्वथा वर्तमानः अपि न सः भूयः अभिजायते य एवं वेत्ति पुरुषम् य एवं वेत्ति च गुणैः सह प्रकृतिम् च गुणैः सह सर्वथा वर्तमानोऽपि सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते न स भूयोऽभिजायते य एवम् वेत्तिपुरुषम् प्रकृतिम् च गुणैः सह <Ses> य एवं पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते <Sles> य एवं वेत्तिपुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते य एवं वेत्तिपुरुषं प्रगतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते